परेतन इमां त्वमिन्द्रमेभ्यः सुपुत्रागुं गुरु दशायां पुत्रानाधेहि पतिमेकादशं सर्वमनोरोजमान शोभन शोभमान कल्याण। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। शरणागत दीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते। ॐ सुमङ्गलीरिजं वधूरिमागुं समेत पश्यत सौभाग्यमस्ते दत्त्वा लाभास्तं विपरेतन इमां त्वमिन्द्रमेभ्यः सुपुत्रागुं सुभगां कुरु दशास्यां पुत्रानाधेहि पतिमेकादशं।